कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः
कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः
कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः
कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः
कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः
कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः
कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम्
सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः
कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कर्णटे च मुक्तावलिम् गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः